हरि ओम् नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः षोडशं दिनम्। अत्र एकवारं गतकक्षायाः पुनर्स्मरणं दृष्ट्वा अग्रे चरामः। तत्र अनुदित्सवर्णस्य च प्रत्ययः अस्य सूत्रस्य मूलपाठं वयं दृष्टवन्तः। तद्वदेव परः सन्निकर्षः संहिता, हलोनन्तराः संयोगः, सुप्तिगन्तं पदम्। एतैः सूत्रैः बोधिताः तिस्रः संज्ञाः अपि अस्माभिः अधीताः। तत्र स्थूलतया वयम् एकवारं पश्यामः। तत्र संहिता इति संज्ञा भवति। कदा भवति चेत् अतिशयितः सामीप्यं तदेव संहिता इति ज्ञायते। अत्र सामीप्यं नाम यदि वर्णः अपरस्मात् वर्णात् परः वा पूर्वः भवति चेत् तत्तु सामीप्यं भवति। परन्तु तत्र परः सामीप्यम् इति चेत् तत्र अत्यल्पव्यवधानं द्वयोः वर्णयोः भवतु यदा भवति तदा परः सन्निकर्षः इति वयं वदामः। अतः मध्ये व्यवधानं तर्हि कथं वयं तस्य मानं करिष्यामः इति चेत् अर्धमात्राधिकव्यवधानशून्यत्वं यत्र अर्धमात्रा वा नो चेत् ततः न्यूनं वा व्यवधानं भवति चेत् तादृशः सन्निकर्षः परः सन्निकर्षः। यत्र परः सन्निकर्षः भवति तत्र संहिता अस्ति, तस्य नाम संहिता इति शास्त्रे उच्यते। तद्वदेव इयं संज्ञा तु द्वयोः वर्णयोः एव भवति। अत्र संहिता नाम तत्र वर्णस्य संज्ञा न भवति। तत्र वर्णयोः मध्ये विद्यमानः कश्चन भावः परः सन्निकर्षः सः भावः एव संहिता इति ज्ञायते। उदाहरणमपि वयं दृष्टवन्तः। तद्वदेव हलः अनन्तराः संयोगः इत्यत्र हलौ च हलश्च इति अलः। अत्र पुनः अर्धमात्राधिकव्यवधानरहित हलयोः संयोगः इति संज्ञा भवति। अत्र पूर्वं ययोः कयोपि वर्णयोः मध्ये अर्धमात्राधिकव्यवधानशून्यत्वं भवति चेत् तत्र संहिता संज्ञा भवति। परन्तु अत्र वर्णद्वयमपि हल् वर्णो भवेत् चेत् तदानीं संयोगसंज्ञा भवति। अतः उदाहरणं गच्छति इत्यत्र चकारचकारयोः संयोगसंज्ञा भवति इति वयं ज्ञातवन्तः। तद्वदेव तृतीया संज्ञा भवति पदम् इति। तत्र सुप्तिगन्तं पदम् इति सूत्रं। यस्य समुदायस्य अन्ते सुप् प्रत्ययः भवति नो चेत् तिङ् प्रत्ययः वा भवति सः समुदायः पदम् इति ज्ञायते। तद्वयं दृष्टवन्तः। अत्र सुप् इत्यनेन 21 सुप् विभक्तिप्रत्ययाः गृह्यन्ते। तद्वदेव तिङ् इत्यनेन 18 लकारप्रत्ययाः तत्र गृह्यन्ते। अत्र सुप् इति प्रत्याहारः सु इत्यस्मात् आरभ्य सुप् पर्यन्तं, पुनः तिङ् इत्यपि प्रत्याहारः। उदाहरणं रामः गच्छति। अत्र राम इत्यत्र अन्ते सु इति प्रत्ययः अस्ति। अतः अयं प्रत्ययः सुप् प्रत्ययः। अतः रामः इति सुबन्तं भवति। अतः पदम् इति ज्ञायते। अतः राम इति प्रातिपदिकं स्वीकुर्मः चेत् तत् पदम् इति न भवति। तद् प्रातिपदिकं, तस्य पदसंज्ञा न भवति। पदसंज्ञा कदा भवति चेत् यदा सुप् प्रत्ययः अन्ते भवति तदानीं तद् पदम् इति ज्ञायते। तद्वदेव गम् इति धातुः, तस्मात् तिङ् प्रत्ययः भवति। तिङ् प्रत्ययः अन्ते अस्ति इति कारणेन तिङन्तं भवति। गच्छति इति तिङन्तं भवति। तेन तस्य पदसंज्ञा भवति।
एतावत्पर्यन्तं वयं ज्ञातवन्तः। इदानीम् अग्रे पश्यामः। अत्र एतावता अस्माभिः तत्र प्रथमं प्रकरणं समापितं। तत्र 15 सूत्राणि वयम् अधीतवन्तः। तत्र उपदेशे अजोनुनासिक इत्येतत् सूत्रं तु लघुसिद्धान्तकौमुद्यां प्रथमे प्रकरणे नास्ति, तथापि अस्माभिः तत्र अधीतं, यतः तस्य ज्ञानं तत्र आवश्यकम् इति कारणेन तत् सूत्रम् अत्र आनीय वयम् अधीतवन्तः। परन्तु आहत्य 15 सूत्राणि वयम् एतावत्पर्यन्तं वयम् अधीतवन्तः। प्रायशः यदि भवन्तः इच्छन्ति वयम् अभ्यासचर्चामपि करिष्यामः। अहं क्विज़् अपि प्रेषितवान्, क्विज़् न पोल् इति अहं गणे प्रेषितवान्। तदनुगुणं वयं चर्चां करिष्यामः अस्याः कक्षायाः अन्ते। अस्तु, इदानीं प्रथमं प्रकरणं समाप्तं। तत्र द्वितीयं प्रकरणं इदानीं वयं प्रविशामः। ततः पूर्वं लघुसिद्धान्तकौमुद्याः पाठ्यक्रमं पश्यामश्चेत् तत्र अस्मिन् वर्गे प्रकरणचतुष्टयं वयं स्वीकृतवन्तः। संज्ञाप्रकरणम्, अच् सन्धिप्रकरणं, हल् सन्धिप्रकरणं, विसर्गसन्धिप्रकरणम् इत्येवं। तत्र संज्ञाप्रकरणम् इदानीं समाप्तम्। अग्रे अच् सन्धिप्रकरणम्। अत्र त्रीणि प्रकरणानि अपि मेलयित्वा वयं सन्धिप्रकरणम् इति वक्तुं शक्नुमः। तत्र अच् सन्धिः अपि भवति, हल् सन्धिः अपि भवति, विसर्गसन्धिः अपि भवति। ततः पूर्वं तत्र पुनः तत्र प्रवेशात् पूर्वं अस्माभिः किञ्चित् ज्ञातव्यम् अस्ति। तत् किम् इति वयम् अद्य पश्यामः। एतावता तत्र इतः एतावत्पर्यन्तम् अस्माभिः गीताप्रवेशस्तरे वा नो चेत् कोविदस्तरे वा अन्यत्र वा अस्माभिः सन्धिपाठः अधीतः। तत्र प्रायशः अस्माभिः 4 भेदाः अस्माभिः दृष्टाः। यथा अच् सन्धिः, हल् सन्धिः, विसर्गसन्धिः, प्रकृतिभावः। अत्र प्रायशः अच् सन्धिः, हल् सन्धिः, विसर्गसन्धिः इति सन्धिः 3 भवति इति ज्ञातवन्तः वयं। तत्र प्रकृतिभावः इति यत्र सन्धेः अवकाशः, सन्धिकार्यं यत्र प्रवर्तितुं न शक्यते तत्र प्रकृतिभावः इति वयं वदामः। तद् वयं पूर्वं पठितवन्तः इति अहं चिन्तयामि। तद्वदेव तादृशमेव अत्रापि प्रकरणम् अत्र विरचितमस्ति। अच् सन्धि, हल् सन्धि, विसर्गसन्धि, प्रकृतिभावः। तद्वदेव अत्र इतोपि एकः भागः अत्र वर्तते। स्वादिः इति, स्वादिसन्धिः इत्यपि एकः भागः अत्र वर्तते। आहत्य 5 अत्र सन्धिः विभाजितः अस्ति। अच्, हल्, विसर्गः, प्रकृतिभावः, स्वादिः इत्येवं। यदि भवन्तः स्वादिः नाम किम् इति ज्ञातुम् इच्छन्ति चेत् तत्र यदि सुप्रत्यययोजनं भवति तत्र किञ्चित् विशिष्टकार्यं तत्र भवति। तद्विशिष्टकार्यं स्वादि इति उच्यते, स्वादिकार्यम् इति उच्यते। तद्वयम् अग्रे प्रायशः अन्ते सन्धिपाठस्य अन्ते वयं पश्यामः तत्र किं कार्यं प्रचलति इति। इदानीम् अस्माभिः किं ज्ञातव्यम् इति चेत् तत्र सन्धिः 5 विभाजितः इति वयं जानीमः। अत्र अस्मिन् लघुसिद्धान्तकौमुद्यां विभागः कथं कृतः इति चेत् अच् सन्धिः प्रकृतिभावः इति एकः विभागः, हल् सन्धिः इति द्वितीयः विभागः, अनन्तरं विसर्गसन्धिः, स्वादिसन्धिः इति तृतीयः भागः। एवं प्रकरणत्रयम् अत्र विरचितमस्ति। अत्र प्रथमं प्रकरणं संज्ञाप्रकरणं, द्वितीयं प्रकरणम् अच् सन्धिप्रकरणम् इति मया उक्तं। तत्र अच् सन्धिः अपि भवति, प्रकृतिभावः अपि तत्र भवति। तृतीये प्रकरणे हल् सन्धिः भवति, चतुर्थे प्रकरणे विसर्गसन्धिः तथा स्वादिसन्धिः अपि भवति। अत्र स्वादिसन्धिः इति पृथक् न उच्यते, विसर्गसन्धिः इत्येव उच्यते। तत्रैव स्वादिकार्याणि कानि भवन्ति इत्यपि तत्र उच्यन्ते। अस्तु, अत्र एतावता सम्यक् अवगतम् इति मन्ये। अत्र एकं स्मारयितुम् अथवा
वक्तुम् इच्छामि। अत्र एतादृशविभागः पाणिनिना न कृतः। अस्माभिः व्याख्याकर्तृभिः नो चेत् अस्माभिः एतादृशविभागः कल्पितः अस्ति। अच् सन्धिप्रकरणं, हल् सन्धिप्रकरणं, विसर्गसन्धिप्रकरणम् एवम् अस्माभिः विभागः कल्पितः, परन्तु पाणिनिना एतादृशः विभागः न कल्पितः इति ज्ञातव्यं। पाणिनीयक्रमे तत्र सर्वाणि सूत्राणि क्वचित् तत्र मिश्रितानि एव भवन्ति। अतः क्रमशः प्रथमं सः पाणिनिः प्रथमम् अच् सन्धिसूत्राणि वदति, अनन्तरं प्रकृतिभावसूत्राणि वदति, अनन्तरं हल् तथा नास्ति। अत्र पाणिनीयक्रमे सूत्राणि मिश्रितानि सन्ति। तस्य मते एतादृशविभागः नास्ति, परन्तु छात्राणां सौलभ्यार्थम् एतादृशविभागः कल्पितः अस्ति इति ज्ञातव्यम्। अस्तु, इदानीं साक्षात् वयं प्रविशामः, अच् सन्धिप्रकरणं प्रविशामः। ततः पूर्वम् आहत्य इदानीं त्रीणि प्रकरणानि सन्ति। तत्र सामान्यतया सन्धिकार्याणि एव भवन्ति। तत्र सन्धिकार्याणि अत्र शास्त्रे कथं भवन्ति इति वयं ज्ञात्वा प्रकरणप्रवेशं वयं करिष्यामः। तत्र कीदृशानि कार्याणि अत्र सन्धिप्रकरणे भवन्ति, ततः परं तानि कार्याणि कथं तत्र शास्त्रे क्रियन्ते, नो चेत् शास्त्रे तेषां कार्याणां विवरणं कथम् अस्ति इति वयम् अत्र पश्यामः। तत्र सन्धिकार्याणि इति चेत् तत्र स्थूलतया त्रीणि कार्याणि तत्र भवन्ति। आदेशः, आगमः, लोपः इत्येवं त्रीणि एव कार्याणि तत्र भवन्ति। उदाहरणं किमपि सूत्रं वयं स्वीकुर्मः, तत्र एतेषु किञ्चित् कार्यं तत्र उक्तं स्यात्। तत्र तेन सूत्रेण आदेशः बोधितः भवति, नो चेत् आगमः बोधितः भवति, नो चेत् लोपः बोधितः भवति। अतः एतानि त्रीणि कार्याणि विहाय अन्यानि कार्याणि तत्र न उक्तानि सन्धिप्रकरणे। अतः आदेशः, आगमः, लोपः एवं कार्यत्रयमस्ति इति वयं चिन्तयामः। इदानीं पृथक् वयं पश्यामः तस्य विवरणं कथं किम् इति। आदेशः इति चेत् शत्रुवधादेशः इति तस्य व्याख्या वर्तते। शत्रुप्रभावः यथा भवति तथा आदेशः तत् कार्यं करोति इति अर्थः। शत्रुः किं करोति? शत्रुः परदेशं गत्वा आक्रमणं करोति। तद्वदेव आदेशः अपि अत्र किञ्चित् स्थानं प्रविश्य तत्र स्थान आक्रमणं करोति इति अर्थः। शत्रुवत् आदेशः प्रवर्तते इति अर्थः। उदाहरणं पश्यामः। अस्तेर्भूः इति एकं सूत्रम्। अस्तेर्भूः इति एकं सूत्रम्। अत्र किम् उच्यते? अस् धातोः भू इति आदेशः भवति। कदा भवति, कथं भवति, कुत्र भवति इति वयं चर्चां न करिष्यामः। अत्र स्थूलतया अर्थः कः इति चेत् अस् धातोः भू इति आदेशः भवति इति अस्य सूत्रस्य अर्थः। कुत्र भवति? उदाहरणम् एकं पश्यामः। अस् धातोः लट् लकाररूपम् अस्ति। अस्ति, अस्ति, स्तः, सन्ति एवं रूपाणि भवन्ति। तत्र भूधातुं स्वीकुर्मः। भूधातोः लट् लकाररूपाणि कथं भवन्ति? भवति, भवतः, भवन्ति एवं रूपाणि भवन्ति। परन्तु उभयोः धातोः अपि लृट् लकाररूपं पश्यामः चेत् समानं भवति। यथा भविष्यति, भविष्यतः, भविष्यन्ति। अस्ति इत्यस्यापि भविष्यति इत्येव रूपं, भवति इत्यस्यापि भविष्यति इत्येव रूपम्। अतः तत् कथम् इति चेत् अत्र एतदेव सूत्रं तत्र कार्यं करोति।
अस् धातोः भू इति आदेशः भवति लृट् लकारे इति वयं स्वीकुर्मः इदानीं अनेन सूत्रेण किम् उच्यते लृट् लकारे अस् धातोः भू इति आदेशः भवति अतः अस् धातोः लृट् लकाररूपाणि भू धातोः यानि रूपाणि भवन्ति तान्येव रूपाणि अस् धातोः अपि भवन्ति इति अत्र उच्यते अतः एव भविष्यति इति रूपं सिद्ध्यति तत्र अतः यदि एतत् सूत्रम् अथवा एतादृशः आदेशः न प्रोक्तः तर्हि किम् अभविष्यत् तदानीं प्रायशः अशिष्यति नो चेत् अश्यति तत् किञ्चित् असाधुरूपम् अभविष्यत् तन्मा भूत् इति आशयेन अत्र अस्तेर्भूः इति सूत्रं भवति तेन भू इति आदेशः अस्थाने भवति ततः भविष्यति इति रूपसिद्धिः भवति तद्वदेव इको एणचि इति एकं सरलं सूत्रम् अस्ति तत्र इकारस्य स्थाने यकारः भवति अत्र यणादेशसन्धिं स्वीकुर्मः चेत् तत्र इकारस्य स्थाने यकारः उकारस्य स्थाने वकारः इति वयं श्रुतवन्तः तत्र उदाहरणं मधु प्लस् अरि इति स्वीकुर्मः चेत् तत्र मधु इति उकारः तत्र अरि तत्र मधु प्लस् अरि इत्यत्र उकारः अस्ति उकारस्य स्थाने वकारः भवति अतः मध्वरि इति रूपं भवति एतत् स्पष्टम् अत्र आदेशः इत्यत्र शत्रुवत् आदेशः इति उक्तं खलु कथम् इति चेत् तत्र अस्तेर्भूः इत्यत्र भविष्यति इति रूपम् इको एनचि इत्यत्र इकारस्य अथवा उकारस्य वकारादेशः भवति तत्र उकारस्य नाशनं कृत्वा अथवा उकारम् अपनीय तत्र वकारः भवति अतः वकारः तत्र गत्वा तत्स्थानस्य आक्रमणं करोति अतः शत्रुवत् सः वकारः प्रवर्तते अतः सः वकारः आदेशः अतः आदेशः नाम गच्छति तत् स्थानस्य आक्रमणं करोति तत्र पूर्वं यः वर्णः भवति तस्य निष्कासनं कृत्वा तस्मिन् स्थाने अयम् आदेशः तत्र भवति अतः शत्रुवत् आदेशः इति उच्यते अत्र उदाहरणम् अस्तिर्भोः इत्यत्र भविष्यति इको एनिचि इत्यनेन मध्वरि एवम् उदाहरणद्वयम् अग्रे पश्यामश्चेत् तत्र आगमः इति चेत् मित्रवदागमः इति सूक्तिः तत्र मित्रं यथा प्रवर्तते तथा आगमः अपि प्रवर्तते इति अर्थः मित्रं किं करोति मित्रम् आगच्छति अस्माकं पार्श्वे उपविशति अस्मान् प्रेषयित्वा अस्माकं स्थाने मित्रं न उपविशति अस्माकं पार्श्वे अस्माभिः सह मित्रमागत्य उपविशति तादृशभावः आगमस्य भवति सो उदाहरणं पश्यामः अतः अत्र किं भवति ओके उदाहरणं दृष्ट्वा वचामः अत्र धुट् इति एकः आगमः अस्ति तेन तत्र धकारः तत्र आदेशः क्षम्यताम् आगमः भवति उदाहरणं षट्सन्तः तत्र षट् प्लस् सन्तः इत्यत्र टकारः सकारः भवति मध्ये तकारागमः भवति अत्र कस्यचित् वर्णस्य निष्कासः न भवति तत्र टकारः अपि भवति सकारः अपि भवति पुनः ताभ्यां सह नूतनः आगमः तकारः अपि भवति अत्र कथं दुटागमः भवति तत्र किं निमित्तम् इति वयं चर्चां न करिष्यामः अत्र आगमः नाम तत्र तकारः भवति चेत् तत्र कस्यापि वर्णस्य लोपः वा निष्कासनं वा परिवर्तनं वा किमपि न भवति तत् पार्श्वे आगत्य तत्र तिष्ठति पुनः नुट् इति अन्यः आगमः अस्ति तत्र नकारागमः भवति उदाहरणं कुर्वन् आस्ते इति उदाहरणं यदि तत्र सन्धिं करिष्यामः कुर्वन्नास्ते इति नकारद्वयं भवति तत्र
एकः नकारः पूर्ववर्ती नकारः, अपरः नकारः नुट् आगमेन विहितः नकारः। अतः नूतनः नकारः पूर्वतननकारस्य पार्श्वे तिष्ठति। अतः मित्रवत् सः नकारः पार्श्वे तिष्ठति। अतः आगमः सर्वदा मित्रवत् भवति, आदेशः सर्वदा शत्रुवत् भवति। अस्तु, एतद् सम्यक् अवगतमिति मन्ये। अग्रे पश्यामः। तत्र अग्रिमं कार्यं भवति सामान्यतया लोपकार्यं। तत्र किं भवति? आदर्शनं लोपः इति वयं पूर्वं सूत्रं दृष्टवन्तः, संज्ञासूत्रं। लोप इत्यस्य कः अर्थः इति आदर्शनम् इति तस्य अर्थः। आदर्शनं नाम उच्चारणशून्यत्वं वा श्रवणशून्यत्वं वा तत्र आदर्शनम् इति अस्मिन् शब्दशास्त्रे उच्यते। अतः आदर्शनं लोपः नाम न दृश्यते, न श्रूयते, न उच्चार्यते सः वर्णः इति आदर्शनम्। अत्र तादृशलोपकार्यमपि तत्र सन्धिप्रकरणे भवितुम् अर्हति। उदाहरणं पश्यामः। एते इमे इति वाक्यं स्वीकुर्मः। अत्र एते इमे, तत्र एकारः भवति, एकार प्लस् इकारः। तत्र एकारस्य अयादेशः भवति। अतः एतय इमे इति भवति। पुनः तत्र क्षम्यतां, एतै एतय न, एतै प्लस् इमे इति भवति, ऐ इति आदेशः। तत्र एत प्लस् यकारः प्लस् इमे इति भवति। तत्र यकारस्य लोपः भवति। अत्र पूर्वं कश्चन वर्णः भवति, तस्य वर्णस्य अदर्शनम् इदानीं जातम्। अतः एत इमे इति अन्तिमं रूपं सिद्ध्यति। तत्र यकारस्य लोपः भवति, तदपि एकं सन्धिकार्यं भवति। पुनः अग्रिमम् उदाहरणमस्ति। अर्जुनः उवाच। तत्र अर्जुनः तत्र विसर्गः अस्ति, प्लस् उवाच। तत्र पुनः तत्र कश्चन सन्धिनियमः भवति। तेन किं भवति? विसर्गस्य लोपः भवति। अत्र अर्जुन उवाच इति एव रूपं तत्र भवति। अत्र अर्जुन उवाच, तत्र विसर्गः भवति। विसर्गस्य लोपः केनचित् नियमेन तत्र विसर्गस्य लोपः भवति। अतः अर्जुन उवाच। अतः आहत्य सन्धिकार्याणि इति चेत् तत्र त्रीणि एव कार्याणि भवितुम् अर्हन्ति। यथा आदेशः, उदाहरणं मध्वरि, तत्र उकारस्य स्थाने वकारः, नो चेत् यणादेशे अन्यत्रापि इकारस्य स्थाने यकारः, नो चेत् उकारस्य स्थाने वकारः। एवं स्थानस्य आक्रमणं करोति, शत्रुवत् आदेशः प्रवर्तते। यत्र आदेशः इति उच्यते तत्र शत्रुवत् कार्यं भवति। अतः स्थाने यः कोऽपि वा भवतु तस्य स्थाने अयम् आदेशः भवति। पुनः स्थानिनः भावः तत्र न भवति। तद्वत् एव आगमः इति चेत् आगमः मित्रवत् कार्यं करोति। यत्र यत्र आगमः उच्यते तत्र स्थानिनः पार्श्वे आगमः आगत्य उपविशति, तिष्ठति इति वयं स्वीकुर्मः। मित्रवत् प्रवर्तते आगमः। लोपः इति चेत् तत्र पूर्ववर्तिनः कस्यचन वर्णस्य आदर्शनं भवति। तत्र तादृशकार्यं यत्र उच्यते तत् कार्यं लोपकार्यम्। अतः आदेशः, आगमः, लोपः, एवं त्रीणि एव कार्याणि अत्र सन्धिप्रकरणे बाहुल्येन दृश्यन्ते। अत्र एतानि विहाय इतोपि एकम् अपि कार्यं तत्र भवति। तद् कार्यम् इति न वदामः, तत्र कार्यरूपेण स्वीकर्तुं शक्नुमः। यथा तद् प्रकृतिभावः इति उच्यते। तत्र प्रकृतिभावः इति चेत् पूर्वं यानि कार्याणि उक्तानि, निश्चयेन तानि कार्याणि यदि तत्र तानि कार्याणि प्रवर्तनीयानि चेत् तत्र केचन नियमाः भवन्ति एव, कानिचन निमित्तानि अपि भवन्ति एव। यदि तादृशं कार्यं प्रवर्तितुं तत्र
निमित्तं सम्यक् अस्ति नो चेत् तत् कार्यं प्रवर्तितुं शक्यते, तथापि तत् कार्यं वयं तस्य कार्यं वयं न कुर्मः, नो चेत् तस्य कार्यस्य निषेधं यत्र क्रियते तादृशः भावः प्रकृतिभावः। उदाहरणं तत्र विवरणम् एवमेव भवति, निमित्ते सति सन्ध्यभावः। यद्यपि तत्र सन्धिकार्यम् अत्र आदेशकार्यं वा आगमकार्यं वा लोपकार्यं वा प्रवर्तितुं शक्यते, तथापि तत् कार्यं वयं न कुर्मः, तस्य कार्यस्य निषेधः यत्र भवति तादृशः भावः प्रकृतिभावः। निषेधः भवति चेत् तत्र प्राकृतिकरूपं यद्भवति तदेव तत्र अन्ते अपि सन्धेः परमपि तत् कार्यं तद्रूपमेव भवति, अतः प्रकृतिभावः इति उच्यते। उदाहरणमेकं पश्यामः। गुरु इमौ इति एकम् उदाहरणं। गुरु इमौ अत्र उदाकः अर्थः द्वौ गुरु, अत्र गुरुः गुरु गुरवः इति रूपाणि। अत्र द्वौ गुरु इति द्विवचनरूपं, गुरुशब्दस्य प्रथमा द्विवचनम्। अतः गुरु इमौ इत्यत्र ऊकार इकारयोः सन्धिः भवितुम् अर्हति। अत्र पुनः यथा पूर्वं दृष्टवन्तः मध्वरि इतिवत् तत्रापि वकारादेशः भवितुम् अर्हति। अत्र ऊकारस्य स्थाने वकारः भवितुम् अर्हति, परन्तु तादृशः सन्धिः अत्र भवितुं न अर्हति, तत्र निषेधः क्रियते। अत्र यः प्राकृतिकरूपं यदस्ति तथैव तिष्ठति, अतः गुरु इमौ इत्येव भवति, तत्र सन्धिः कदापि नैव भवति। अतः तादृशभावः प्रकृतिभावः इति उच्यते। तद्वत् एव ये अत्र बाला इति टङ्कनदोषः अस्ति, क्षम्यताम्। अत्र ये बाला आगच्छ इति उदाहरणं। तत्र बाला आगच्छ, तत्र आकारः अस्ति, पुनः आगच्छ इत्यत्रापि आकारः अस्ति। अत्र उभयोः आकारयोः अपि सवर्णदीर्घसन्ध्या तत्र आकारादेशः भवितुम् अर्हति, परन्तु तादृशः आकारादेशः तत्र निषिध्यते। अतः अयमपि प्रकृतिभावः इति उच्यते। अत्र पुनः वयम् अस्मिन्नेव प्रकरणे अच् सन्धिप्रकरणे एव अन्ते वयं प्रकृतिभावम् अपि वयं पश्यामः, तदानीं विस्तरेण वयं पश्यामः। इदानीं प्रकृतिभावो नाम यत्र निमित्तं सम्यक् भवति, सूत्राणि सन्धिकार्याणि कर्तुं सन्धिकार्याणि तत्र प्रवर्तितुं शक्यन्ते, तथापि तत्र कार्यं न भवति, सन्धिकार्यं यत्र निषिध्यते तत्र प्रकृतिभावः इति वयं वदामः। अतः आहत्य चत्वारि कार्याणि, वस्तुतः त्रीणि एव मुख्यानि कार्याणि, अन्ते प्रकृतिभावः इति निषेधकार्यमेव। अतः तत्र विशिष्टकार्यं किमपि नास्ति, तत्र पूर्वतनकार्यस्य निषेधः अत्र क्रियते। अतः त्रीणि कार्याणि +1, आदेशः, आगमः, लोपः, प्रकृतिभावः इत्येवम्। तत्र प्रकृतिभावसन्धि उदाहरणे किञ्चित् सन्देहः अस्ति। हे बाला इति प्लुतः अस्ति किल, अहं चिन्तयन्ती अस्मि हे राम इति ह्रस्वं भवति किल, प्लुतः अपि भवितुम् अर्हति वा इति। तत्र प्लुतः एव भवति, अत्र ह्रस्वः न। आमां रामः रामौ रामाः, हे राम इति पठितवन्तः वयं सर्वे। लेखनसमये ये राम इति ह्रस्वस्वरेण लिखामः, परन्तु तत्र प्लुतः एव भवति। ओ प्लुतः अपि उच्चारणसमये हे बाला इति दीर्घं भवति वा? आमां, हे बाला अत्र आगच्छ इति। अस्तु, धन्यवादः। अस्तु। हरि ओम्। हरि ओम्। हरि ओम्। तत्र कः सन्धिः भवति? कुत्र कुत्र? कृपया वदतु। मित्रवत् आगमः उदाहरणम् अस्ति, षट्सन्धः। कः सन्धिः भवति तत्र? सन्धिः न, अत्र आगमकार्यं भवति, तदपि सन्धिः इति उच्यते। तत्र धुट् इति आगमः भवति। कः वर्णः आगच्छति? तकारः, तकारसकारयोः मध्ये विद्यमानः तकारः आगमः तत्र। तकारसकारयोः मध्ये आम्, तकारस्य आगमनं वा? तकारस्य आगमः।
तालव्यतकारस्य आगमः तत्र। सन्धिः नाम किं तत्? तद् वयम् अग्रे पश्यामः, इदानीं चिन्ता मास्तु। हरि ओम्। नमस्ते महोदय। नमस्ते। अत्र अदर्शनं लोपः उदाहरणं दत्तवान्। एत इमे, अत्र एते इमे एव भवितुम् अर्हति खलु। एते इमे अत्र यान्तमन्तसन्धि कृत्वा अत्र एतै प्लस् इमे आगच्छति खलु। न तत्र न एते भवति, परन्तु तत्र अयादेशः भवति, ऐ इति आदेशः भवति। एतै प्लस् इमे, एतै इमे इति रूपं भवति अन्ते। तत्र यकारस्य लोपः भवितुम् अर्हति। एत इमे इति यकारः अपि तत्र भवितुम् अर्हति। तत्र त्रीणि रूपाणि भवन्ति, एते इमे, एतै इमे, एत इमे। न न न एतत् सरलपाठः भवति। यदि भवती पूर्वं सन्धिपाठम् अधीतवती तदानीं तत्र भवति खलु अयं विषयः, एकारस्य लोपः तत्र भवति। अस्तु महोदय, तत्र लोपः इति तत्र विसर्गस्य लोपः वा यान्तमन्तलोपः वा किमपि भवतु, तत्र तस्मात् अनन्तरम् अन्यसन्धिः न भवितुम् अर्हति खलु। तदपि प्रकृतिभावः इति स्वीकर्तुं शक्नुमः वा तत्र न वा? तत्र कश्चन विषयः अस्ति, वयं विस्तरेण वयम् अग्रे पश्यामः तत्र। धन्यवादः। अस्तु। वृक्षच्छाया अपि आगमः इति कर्तुं शक्यते वा? वृक्षच्छाया तत्र चकारम् आगच्छति। आम् आम्, तत्र तुगागमः भवति। आम्, तदपि आगमः एव। आम्, धन्यवादः। धन्यवादः। इदानीम् अग्रे गच्छामः। अतः वयम् इतः परं सन्धिप्रकरणं वयं स्वीकुर्मश्चेत् तत्र सामान्यतया अधिकतया इदानीं पूर्वं वयं संज्ञाप्रकरणे संज्ञासूत्राणि वयं दृष्टवन्तः, परन्तु सन्धिप्रकरणे अधिकतया तत्र विधिसूत्राणि एव तत्र भवन्ति। तत्र विधिसूत्रेषु एतानि कार्याणि एव तत्र बाहुल्येन उक्तानि भवन्ति। अत्र आदेशकार्यं वा भवतु, आगमकार्यं वा लोपकार्यं वा, तत्र किञ्चित् कार्यं तत्र विधिसूत्रेषु उक्तं भवति। तद्वयम् अग्रे पश्यामः। एतानि कार्याणि तत्र हच् सन्धौ एव एतानि कार्याणि भवन्ति, नो चेत् हल् सन्धौ एव एतानि कार्याणि भवन्ति इति न। तत्र पञ्चसन्धीन् वयं दृष्टवन्तः। तत्र सर्वत्रापि एतानि एव कार्याणि तत्र भवितुम् अर्हन्ति। अस्तु, धन्यवादः। वयम् अग्रिमकक्षायां मेलिष्यामः।